अभिवादये अहमस्मि गवीशद् द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी ह्यः दृश्यश्रव्यमाध्यमेन अर्थसङ्कल्पप्रस्तुतेः परम् आयोज्यमाने उपवेशने सहभागितां कृतवान्। एतदुपवेशनं MSME अर्थात् सूक्ष्मलघुमध्यमोद्यमक्षेत्रेषु विकासगतिवर्धनाय विनिर्माणार्थं निर्यातार्थं वा केन्द्रितमासीत्। प्रधानमन्त्री तत्र उक्तवान् यत् विगतेषु 10 वर्षेषु सततं कृतानां परिष्कारकार्याणां प्रभावः देशस्य निर्मितिक्षेत्रे किं वा निर्यातक्षेत्रे स्पष्टरूपेण दृश्यमानमस्ति। ऋणसुविधायाम् अथ अनुपालनपद्धत्यां सारल्येन देशे उद्योगक्षेत्रे वृत्तिक्षेत्रे च भद्रं वातावरणं निर्मितम् अस्ति इति। अर्थसङ्कल्पनायां कृतानां परिवर्तनकार्योपायानां प्रभाविरीत्या कार्यान्वयनं सुनिश्चितं कर्तुं प्रधानमन्त्री तत्र सबलमुक्तवान्। असौ उक्तवान् यत् अनुसन्धाननवाचाराभ्यां पारम्परिकनिर्मितिः आधुनिकप्रवृद्धिना सम्पृक्ता यदि भवेत् तर्हि देशः विश्वविजेता भवितुमर्हति। प्रधानमन्त्री तत्रैव उक्तवान् यत् एतस्याम् अस्थिरतायां सत्यामपि विश्वाय भारतं विकासकेन्द्रत्वेन विद्यमानमस्ति इति। दुनिया राजनीतिक अनिश्चितता के दौर से गुजर रही है। पूरी दुनिया भारत को एक ग्रोथ सेंटर के तौर पर देख रही है। कोविड संकट के दौरान जब ग्लोबल इकोनॉमी में मंदी आई तब भारत ने ग्लोबल ग्रोथ को रफ्तार दी। ये ऐसे ही नहीं हो गया। हमने आत्मनिर्भर भारत के विजन को आगे बढ़ाया और रिफॉर्म्स की अपनी गति को और तेज किया। हमारे प्रयासों से इकोनॉमी पर कोविड का प्रभाव कम हुआ। इससे भारत को तेज गति से बढ़ने वाली अर्थव्यवस्था बनाने में मदद मिली। बेल्जियम देशस्य राजकुमारी एस्ट्रिड इत्येषा दिल्ल्यां प्रधानमन्त्रिणं नरेन्द्रमोदिनम् अमिलत्। प्रधानमन्त्री नरेन्द्रमोदी एक्स इति जनसञ्चारपटले इमां सूचनां प्रकाशितवान्। असौ राजकुमारी एस्ट्रिड इत्येतया क्रियमाणं 300 सदस्यीयस्य आर्थिकाभियानस्य नेतृत्वं प्रशस्तवान्। अथ उक्तवान् यत् एषः पदक्षेपः व्यापार प्रविधि रक्षा कृषि जीवन विज्ञान नवाचार कौशलशिक्षादि क्षेत्रेषु नूतनावसरान् जनयिष्यति। अनेन उभयोः देशयोः जनतायाः समक्षम् अनन्ताः अवसराः भविष्यन्ति इति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या राष्ट्रपतिभवने द्विदिवसीयं विजिटर अर्थात् परिदर्शकसम्मेलनं सम्बोधितवती। सम्मेलनस्य द्वितीये दिवसे राष्ट्रपतिपदासीना सम्बोधने उक्तवती यत् वर्तमानसमये वयं स्वाधीनभारतस्य अमृतकाले स्मः। एतस्मिन् च काले अस्माभिः विश्वस्मिन् शिक्षाक्षेत्रे अग्रणी भूमिकायाः प्रतिपादनदिशि अवधातव्यम्। अवधेयं यत् भारतस्य राष्ट्रपतिः सर्वेषां केन्द्रीय विश्वविद्यालयानाम् अथ उच्चशिक्षासंस्थानानां विजिटर अर्थात् परिदर्शकः भवति। भारतस्य राष्ट्रपतिवर्या अधुना 84 केन्द्रीयोच्चशिक्षासंस्थानानां परिदर्शिका अस्ति। 21वीं सदी के पहली चौथाई के अंत में हम स्वाधीन भारत के अमृतकाल से गुजर रहे हैं। इस सदी के पूर्वार्ध के संपन्न होने के पहले ही भारत को विकसित देश बनाने का हमारे राष्ट्रीय लक्ष्य है। इस लक्ष्य को प्राप्त करने के लिए शिक्षण संस्थानों से जुड़े सभी लोगों को तथा विद्यार्थियों को ग्लोबल माइंडसेट के आधार पर आगे बढ़ना होगा। ये प्रयास होना चाहिए कि भारत के उच्च शिक्षा संस्थानों से के प्रति दूसरे देश आकर्षित हो तथा अन्य देशों के शिक्षण संस्थानों से हमारे देश की उच्च शिक्षा व्यवस्था का जुड़ाव बढ़े।
तत्रैव राष्ट्रपतिभवने आयोजितस्य परिदर्शकसम्मेलनस्य समापनसत्रं सम्बोधयन् केन्द्रीयशिक्षामन्त्री धर्मेन्द्रप्रधानः उक्तवान् यत् केन्द्रप्रशासनं शीघ्रमेव भारतीयोच्चशिक्षायोगस्य सङ्घटनसम्बद्धं विधेयकं संसदि उपस्थापयेत्। असौ उक्तवान् यत् राष्ट्रियशिक्षानीतेः लक्ष्यानुगुणम् एषः आयोगः उच्चशिक्षणसंस्थानानि सशक्तानि विकसितानि च कर्तुं कार्यं करिष्यति इति। Our government is soon going to bring before Parliament the Higher Education Commission of India bill in order to strengthen and empower our higher education institutions. HECI will mark a paradigm shift in higher education system with the objective to create a more streamlined, responsive and effective regulatory accreditation and standardization framework that enables institutions to reach their full potential. HECI is a key component of the NEP vision for higher education reform that has potential to drive the development agenda for a Vikasit Bharat. दिल्ल्यां मार्गेषु गतरात्रौ 9:00 द्विवादनं यावत् सुरक्षाभियानं प्रवर्तितं गतम्। अत्रान्तरे आरक्षिमहानिदेशकं समेत्य वरिष्ठाः आरक्ष्यधिकारिणः सम्मिलिताः अभवन्। दिल्ल्यारक्षिबलानुसारम् एतस्य सुरक्षाभियानसञ्चालनस्य मुख्यमुद्देश्यं जनेषु विश्वासस्य, अपराधेषु भयस्य च उत्पादनम् अस्ति इति। केन्द्रीय स्वास्थ्य परिवार कल्याण मंत्री जगत प्रकाश नड्डा नवदिल्ली स्थितस्य राष्ट्रीय स्वास्थ्याभियानस्य मिशन इति संचालन समूहस्य नवमोपवेशनस्य अध्यक्षतां कृतवान्। एतस्मिन् उपवेशने स्वास्थ्य सेवा वितरणं संवर्धयितुम् अथ राष्ट्रीय स्वास्थ्याभियानस्य उद्देश्यं प्राप्तुं सम्बद्धेषु महत्त्वपूर्णेषु विषयेषु चर्चा समाचरितं गता। अत्र महत्वपूर्णे उपवेशने केन्द्रीय स्वास्थ्य परिवार कल्याण राज्यमंत्री प्रतापराव जाधवः, अनुप्रिया पटेलः, नीति आयोगस्य उपाध्यक्षः वी.के. पॉल इत्येषः अथ भारतप्रशासनस्य अन्येषां मन्त्रालयानां वरिष्ठाधिकारिणः उपस्थिताः आसन्। ध्येयं यत् मिशन स्टीयरिंग ग्रुप इति समूहः राष्ट्रीय स्वास्थ्याभियानस्य अन्तर्गतं सर्वोच्चं नीतिनिर्माणसञ्चालनसंस्थानमस्ति, यद्धि स्वास्थ्यक्षेत्राय व्यापकनीतिः दिशः च प्रददाति। केन्द्रीय कृषि मंत्री शिवराज सिंह चौहानः राजस्थानस्य जोधपुरे आयोजिते कृषक मेला कार्यक्रमे सम्मिलितः अभवत्। अत्रावसरे असौ वार्ताहरैः समं संवादक्रमे एकं राष्ट्रम् एकं निर्वाचनम् इत्येतस्य आवश्यकतायै बलं प्रदत्तवान्। शिवराज सिंह चौहानः उक्तवान् यत् 6 मासेषु देशे विविधानि निर्वाचनानि आयोज्यन्ते, येन विकासकार्याणि पिनद्धानि भवन्ति अथ देशस्य कोटिशः रूप्यकाणि नष्टानि भवन्ति। अतः एकं राष्ट्रम् एकं निर्वाचनम् इति योजना एतस्य कालस्य आवश्यकता अस्ति। आर्थिकरूपेण वञ्चितवर्गेभ्यः दिल्ली स्थितेषु विद्यालयेषु प्रवेशार्थम् अद्य ड्रॉ इति कर्षणसुविधा समाचरिता स्यात्। एतस्मिन् विषये सूचयन् दिल्ल्याः शिक्षामन्त्री आशीष सूदः उक्तवान् यत् साम्प्रतं यावत् 2.5 आवेदनानि प्राप्तानि। एतेषु सार्वजनिककर्षणमाध्यमेन 38,000 आवेदकानां चयनं भविष्यति। शिक्षामन्त्री एतदपि कथितवान् यत् आवेदकाः प्रवेशे न कथमपि समस्याः अनुभवन्तु, तदर्थं विशेषावधानं क्रियमाणमस्ति। पंजाब प्रदेशे अनेकेषां कृषकनेतॄणां निगडनम् अथ पंजाब प्रशासनेन समं संवादस्य असफलतायाः अनन्तरम् अद्य कृषकाः चण्डीगढनगरं प्राप्नुयुः। कृषकाणां प्रदर्शनमालक्ष्य अनेके प्रवेशमार्गाः पिनद्धाः सन्ति। तावत् भगवन्तमान् इत्येषः मुख्यमन्त्रिपदं त्यजेत् इति विपक्षस्य अस्ति अभियाचना। हिमाचलप्रदेशस्य मनालीस्थले अनारतं जायमानेन हिमपातेन जनजीवनं दुष्प्रभावितं सञ्जातं। न केवलं स्थानीयाः प्रत्युत पर्यटकाः अपि जलस्य अल्पताम् अथ विद्युत्समस्याम् आलक्ष्य चिन्तिताः दृष्टिङ्गताः। चतुर्थं खेलो मास्टर्स गेम्स इत्येतस्य खेलस्य आयोजनम् एप्रिल मासे दिल्ल्याम् आयोजयिष्यते। एतस्मिन् आयोजने देशस्य 26 राज्यानां प्रायः 2,200 क्रीडकाः सहभागितां समाचरिष्यन्ति। प्रधानमन्त्रिणः नरेन्द्रमोदिनः फिट इंडिया इति उपक्रमस्य अन्तर्गतम् आयोज्यमानस्य एतस्य खेलस्य उद्देश्यं वर्धमानायुवर्गीयजनानां मध्ये खेलद्वारा स्वास्थ्यलाभविषये जागरूकीकरणमस्ति। एतस्यां प्रतियोगितायां 11 खेलेषु
त्रिंशत्तः 70 वर्षायुर्वर्गस्य क्रीडकाः स्वीयं खेलकौशलं प्रदर्शयिष्यन्ति। तावत् दिल्ल्यां समाचरिते एकस्मिन् उपवेशने उक्तखेलानाम् आयोजनमुद्दिश्य चर्चा जाता। भारतीयं दलं चैम्पियन्स् ट्रॉफी इत्येतस्याः क्रिकेट् प्रतियोगितायाः निर्णायकचक्रं प्रविष्टवत्। दुबई क्रीडाङ्गणे खेलितायां प्रथमोपान्त्यचक्रीयस्पर्धायां भारतीयदलेन 4 क्रीडकानां हानिपुरस्सरम् ऑस्ट्रेलिया वृन्दं पराजितम्। अद्य तावत् लाहौर क्रीडाङ्गणे आयोज्यमानायां द्वितीयोपान्त्यचक्रीयस्पर्धायां न्यूजीलैण्ड् दलस्य साम्मुख्यं दक्षिणाफ्रीकादलेन समं भवेत्। अतः परं विजेतृदलस्य साम्मुख्यं रविवासरे आयोज्यमाणे निर्णायकचक्रीये द्वन्द्वे भारतेन समं भविष्यति। वार्तानाम् अन्ते तावत् प्रमुखाः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य आजीविका विषयमधिकृत्य आयोज्यमाने सम्मेलने सहभागितां समाचरेत्। निवेशार्थव्यवस्था नवाचार सन्निभेषु विषयेषु भवेत् चर्चा। राष्ट्रपतिपदसम्भालनानन्तरं यूएस कांग्रेस इत्यत्र प्रकाशितं स्यात् ट्रम्प इत्येतस्य भाषणं। टैरिफ इति वाणिज्यिककरविषये प्रसिद्धः ट्रम्प इत्येषः अद्य कर्तुं शक्नोति नूतनाः कतिपयघोषणाः। कृषकनेतॄणां निगडनम् अथ पंजाब प्रशासनेन समं संवादस्य असफलतायाः अनन्तरम् अद्य चण्डीगढनगरं प्राप्नुयुः कृषकाः। अनेके प्रवेशमार्गाः पिनद्धाः। भगवन्तमान् इत्येषः मुख्यमन्त्रिपदं त्यजेत् इति विपक्षस्य अभियाचना। दिल्ल्यां गतरात्रौ प्रवर्तितं गतं सुरक्षाभियानं। मार्गेषु दृष्टिङ्गताः आरक्षिमहानिदेशकं समेत्य वरिष्ठाः आरक्ष्याधिकारिणः। जनेषु विश्वासस्य अपराधिषु भयस्य च उत्पादनमस्ति सुरक्षाभियानस्य मुख्यमुद्देश्यम्। ऑस्ट्रेलिया दलं पराजित्य चैम्पियन्स् ट्रॉफी इति प्रतियोगितायाः निर्णायकचक्रे प्रविष्टवत् भारतीयं दलम्। अद्य न्यूजीलैण्ड् दक्षिणाफ्रीका दलमध्ये आयोजिता स्यात् द्वितीया उपान्त्यचक्रीया स्पर्धा। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।